పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి ఓం నమో భగవతి పరాశక్తే చీకాని యోగిని నివాసిని అట్టనివాసిని पीठे महापीठे श्रीं ह्रीं ऐं सौः सर्वकार्यार्थसाधिनी योगिनी योगपीठस्थिते त्रिक्षरी त्रिपदे त्रिकोणनिवासिनी वेताला अपस्मारयक्षराक्षसभूतप्रेतपिशाचोपद्रवनिवारिणि आय एह्येहि बान्धव भ्रातृपरिजनहित मम वज्रशरीरं कुरु कुरु स्वकुलस्थितं राजकुलस्थितं सुषुप्तिस्थितं जागत्स्थितं दिक्षुस्थितं गृहस्थितं बाह्यस्थितम् अन्तःस्थितम् गृहपरिवारान् रक्ष रक्ष सर्वशङ्का विनाशय विनाशय एकाक्षरी द्व्यक्षरी त्र्यक्षरी पञ्चाक्षरी कालमृत्युं निवारय निवारय बन्धय बन्धय श्रावय स्रावय ग्रासय ग्रासय ओज्ञानपीठप्रसादिनी जालन्धरपीठप्रसादिनि कामगिरिपीठप्रसा अवदिनी देवी त्वत्प्रसादं कुरु कुरु एकाहित ब्याहित त्रयाहित चातुद्दीकादि सर्व ज्वराणाशय नाशय नाशय सर्वं भर्त्सय भर्त्सय विषज्वरं नाशय नाशय आयिं इन्द्रवज्रेण यमदण्डेन गरुडपक्षवातेन महाकाळी स्वरूपिणी सर्व अनर्थना सर्वानर्थानाम् आपदो विद्रावय विद्रावय निर्भयं कुरु कुरु मां रक्ष रक्ष मम अभयम् गुरु कुरु सर्वविद्यावाद्धोरणिं कुरु कुरु ऐं क्लीं सौः सौः क्लीं ऐं मम सर्वजनवसं कुरु कुरु मम दुरितान् हुं फट् स्वाहा